अस्मिन् वने चतुर्दन्तः नाम गजः मित्रैः सह वसति स्म। एकदा ग्रीष्मकाले महान् अनावृष्टिः अभवत्। हस्तिनां राजा चतुर्दन्तः जलम् अन्विष्य स्वसेनया सह एकं सरोवरं प्राप्तवान्। तत्र बहवः शशकाः वसन्ति स्म। हस्तिनः जलं पिबन्तः शशकान् पादैः पीडितवन्तः। तदा लम्बकर्णः नाम शशकः एकम् उपायम् अचिन्तयत्। सः चतुर्दन्तस्य समीपं गत्वा अवदत्, हे महाराज, एतत् सरोवरः सोमदेवस्य अस्ति। तव आगमनेन सः कुपितः अस्ति। यदि पुनः पुनः अत्र आगमिष्यति तर्हि सर्वे सोमदेवस्य क्रोधेन भस्मीकृतः भविष्यति। एवमेव लम्बकर्णः सरसि सोमदेवस्य प्रतिबिम्बम् अपि दर्शितवान्। चतुर्दन्तः भीतः अवदत् च, भविष्ये कदापि अहं तथा मम मित्राणि च अत्र न आगमिष्यति। एवं शशकः स्वयं तथा स्वमित्रान् च रक्षितवान्।